प्रथमम् अकृण्वन्मनोषस्य प्रथममायुम् मनुषस्य शासानि आयुम् प्रथममग्ने त्वा शासानि मनुषस्य कृण्वन्निडा कृण्वन् प्रथमम् अकृण्वन्मनोषस्य प्रथममायुम् मनुषस्य शासानि आयुमायवे शासानि पितुः आयव आयुम् प्रथममग्ने त्वा शासानि मनुषस्य कृण्वन्निडा कृण्वन् प्रथमम् कृण्वन्मनोषस्य प्रथममायुम् मनुषस्य शासानि आयुमायवे शासानि पितुः आयवे देवाः देवा आयव आयुम् प्रथममग्ने त्वा यदुःशासानि मनुषस्य कृण्वन्निडा कृण्वन् प्रथमम् कृण्वन्मनोषस्य प्रथममायुम् मनुषस्य शासानि आयुमायवे शासानि पितुः आयवे देवाः देवा पुत्रः देवा आयव आयुम् प्रथममग्ने त्वा पुत्रो यत्पितुः शासानि मनुषस्य कृण्वन्निडा कृण्वन् प्रथमम् कृण्वन्मनोषस्य प्रथममायुम् मनुषस्य शासानि आयुमायवे शासानि पितुः आयवे देवाः देवा पुत्रः नहुषस्य पुत्रो ममाकस्य नहुषस्य कृण्वन् देवा आयव आयुम् प्रथममग्ने त्वा ममाकस्य पुत्रो यत्पितुः शासानि मनुषस्य कृण्वन्निडा कृण्वन् प्रथमम् कृण्वन्मनोषस्य प्रथममायुम् मनुषस्य शासानि आयुमायवे शासानि पितुः आयवे देवाः देवा कृण्वन् पुत्रः नहुषस्य ममाकस्य नहुषस्य विश्वतिम् ममाकस्य जायाते नहुषस्य कृण्वन् देवा आयव आयुम् प्रथममग्ने त्वा जायाते ममाकस्य पुत्रो यत्पितुः शासानि मनुषस्य कृण्वन्निडा कृण्वन् प्रथमम् कृण्वन्मनोषस्य प्रथममायुम् मनुषस्य शासानि आयुमायवे शासानि पितुः आयवे देवाः देवाः कृण्वन् पुत्रः नहुषस्य ममाकस्य नहुषस्य विश्वतिम् ममाकस्य जायाते